हर हर नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च हर हर नमः सोमाय च रुद्राय च नमः नमस्ताम्राय च चारुणाय अरुणाय च नमः नमः शङ्गाय च पशुपतये च पशुपतय इति पशुपतये च नमः नमः उग्राय च भीमाय च नमः नमो अग्रे वदाय च अग्रे वदायेत्यग्रे वदाय च दूरे वदाय च दूरे वदायेति दूरे वदाय च नमः नमो हन्त्रे च हनीयसे च नमः नमो वृक्षेभ्यो हरिकेशेभ्यो नमः हरिकेशेभ्य इति हरिकेशेभ्यः नमस्ताराय नमः नमः शम्भवे च शम्भव इति शम्भवे च मयो भवे च मयो भव इति मयः भवे च नमः नमः शङ्कराय च शङ्करायेति शङ्कराय च मयस्कराय च मयस्करायेति मयः कराय च नमः नमः शिवाय च शिवतराय च शिवतरायेति शिवतराय एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च एकत्रिंशश्च मे त्रयस्त्रिंशश्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशश्च मे षट्त्रिंशश्च मे चत्वारिंशश्च मे चतुश्चत्वारिंशश्च मे अष्टाचत्वारिंशश्च मे वाजश्च प्रसवश्चापिजश्च क्रतुश्च सुवश्च मूर्धा च व्यज्ञियश्चान्त्यायनश्चान्त्यश्च भुवनश्चाधिपतिश्च